हरिः ॐ स्वस्ति नः इन्द्रो बृहस्पतिर्वाः स्वस्ति नः पूरुषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नः बृहस्पतिर्दधातु पुरुषादस्वामरुतः पूष्णिमातरः सोऽहं यावानो विदधेतु जगमायः अग्निजिह्वा मानवः सूरचक्षुषो विश्वेनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाच्छदिजत्राः स्थिरैर्गुंहृष्टवागुं शतमेनो शरदो अन्तिदेवा यत्र नश्चक्रा जरसं तनूना महापित्रासो यत्र पितरो भवन्ति मानो मदितिर्जीरयन्तु माता स पिता स पुत्रः विश्वेनो देवा सैजन्तुः द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिः विश्वे देवाः शान्तिः सर्वगुं शान्तिः सामा शान्तिरेति यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो नमः सुशान्तिर्भवतु सर्वारिष्टशान्तिः श्रीमन्महागणाधिपतये नमः उमामहेश्वराभ्यां नमः लक्ष्मीनारायणाभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सजीपुरन्दराभ्यां नमः वास्तुदेवताभ्यां नमः कुलदेवताभ्यां नमः ग्रामदेवताभ्यां नमः स्थानदेवताभ्यां नमः सर्वेभ्यो देवेभ्यो मातृपितृचरणकमलेभ्यो नमः गुरुचरणकमलेभ्यो सिद्धबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः।